जगज्जालपालं कनत्कण्ठमालं शरच्चन्द्रपालं महादैक्यकालं नभोनीलकायं दुरावारमायं सुपद्मासहायं भजेहं भजेहं सदाम् भोजिवासं जगत्सन्निवासं शतादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसत् भजेहं भजेहं रमाकण्ठहारं श्रुतिव्रतसारं जलान्तर्विहारं धराभारहारम् चिदानन्दरूपं मनोग्नेश्वरूपं धृतानेकरूपं भजेहं, भजेहं। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवनवीनम् जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेहं भजेहं कृतां नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलम् निरस्तात् शूलं भजेहं भजेऽहं समस्तामरेशं विरेपाफकेशं जगद्बिम्बलेशं हृदाकाशवेशं सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेहं भजेहं, भजेहं। सुराली बलिष्ठम् त्रिलोकी वरिष्ठम् गुरूणाम् गरिष्ठम् स्वरूपैकनिष्ठम् सदा युद्धधीरम् महावीरवीरम् भवाम् बोधितीरम् भजेहं भजेहम् भजे रमावामभागं, तलालग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परितं भजेहं भजेहम् इदं यस्तु नित्यं समाधाय चित् పఠేదం కంఠహారం మురారే సవిష్ణోర్విశోకం ధ్రువం యాతికం జరాజన్మశోకం పునిర్విందే ఇది శ్రీ పరమహంసస్వామి బ్రహ్మానంద విరచితం శ్రీహరిస్తోత్రం సంపూర్ణం